अथ पञ्चमोऽध्यायः राजोवाच भगवन्तं हरिं प्रायो न भजन्त्यात्मवित्तमाः तेषामशान्तकामानां का निष्ठा विजेतात्मनाम् चमसवाच मुखबाहुरुपादेभ्यः पुरुषस्याश्रमैः सह चत्वारो जज्ञिरेवर्णा गुणैर्विप्रादय पृथक् य येषां पुरुषं साक्षात् आत्मप्रभवमीश्वरं न भजन्त्येव जानन्ति स्थानाद् भ्रष्टा पतन्यदा दूरे हरे कथा केचित् दूरे चाच्युत कीर्तनाः स्त्रियशूद्रादयश्चैव तेनुक्कं प्याभवादृशां विप्रराजन् यवैश्यौ च हरे प्राप्ता पदान्तिकं श्रौतेन जन्मनाथापि मुह्यन्त्याम्नाय वादिनः कर्मण्यकोविदास्तब्धा मूर्खा पण्डितमानिनः वदन्ति चाटुकान्मूढा यया माद्व्या गिरोत्सुकाः रजसा घोरसङ्कल्पाः कामुका अहिमन्यवः दाम्बिका मानिनः पापा विहसन्त्यच्युतप्रियान् वदन्ति तेऽन्योन्यमुपासितस्त्रियो गृहेषु मैथुन्यपरेषु चाशिषः यजन्त्यसृष्टान्न विधानदक्षिणम् वृत्यै परं घ्नन्ति पशून तद्विदः श्रिया विभूत्या बीजनेन विद्यया त्यागेन रूपेण बलेन कर्मणा जातस्मयेनान्धधियः सहेश्वरान् सतो वमन्यन्ति हरिप्रियान् कलाः सर्वेषु शश्वत् तनोभृत्स्ववस्थितं यथा खमात्मानमभीष्टमीश्वरं वेदोपगीतं च न शृण्वते बुधा मनोरथानां प्रवदन्ति वार्तया लोके व्यवायामिषमद्य सेवा नित्यास्तु जन्तोर्न हि तत्र चोदना व्यवस्थितिस्तेषु विवाहयज्ञ सुराग्रहैरासु निवृत्तिरिष्टा धनं च धर्मैकफलं यतो वै ज्ञानं स विज्ञानमनुप्रशान्ति गृहेषु युञ्जन्ति कलेवरस्य मृत्युं न पश्यन्ति दुरन्तवीर्यम् यद्घ्राणभक्षो विहितः सुराया तथा पशोरालबनं न हिंसा एवं व्यवाय प्रजया नरत्या इमं विशुद्धं न विदुस्वधर्मम्
ये त्वनेवं विदो सन्तः स्तब्धा सदभिमानिनः पशून् द्रुह्यन्ति विश्रब्धाः प्रीत्यक्खादन्ति ते च तान् द्विषन्तः परकायेषु स्वात्मानं हरिमीश्वरम् मृताके सानो बन्धेऽस्मिन् भद्दस्नेहा पतन्त्यदः ये कैवल्यमसम्प्राप्ता ये चातीताश्च मूढता त्रैवर्गिका ह्यक्षणिका आत्मानं घातयन्ति ते ये त आत्महनो शान्ता अज्ञाने ज्ञानमानिनः सीदन्त्यकृतकृत्या वै कालध्वस्तमनोरथाः हित्वात्यायासरचिता गृहापत्यसुहृच्छ्रियः तमो विशन्त्यनिच्छन्तो वासुदेव पराङ्मुखाः राजोवाच कस्मिन् काले स भगवान् किं वर्ण कीदृशो नृभिः नाम्ना वाक्येन विधिना पूज्यते तदिहोच्यताम् करभाजन उवाच कृतं त्रेता द्वापरं च कलिरित्येषु केशवः नानावर्णाभिधाकारो नानैव विधिनेज्यते कृते शुक्लश्चतुर्बाहोर्जटिलो वल्कलम्बरः कृष्णाजिनोपवीताक्षान् बिभ्रदण्डकमण्डलो मनुष्यास्तु तदा शान्ता निर्वैरा सुहृदः समाः यजन्ति तपसा देवं शमेन च दमेन च हंसः सुपर्णो वैकुण्ठो धर्मो योगेश्वरो मलेय हंसः सुपर्णो वैकुण्ठो धर्मो योगेश्वरो मलः ईश्वरपुरुषो व्यक्तः परमात्मेति गीयते त्रेतायां रक्तवर्णोऽसौ चतुर्बाहुस्त्रिमेखलः हिरण्यकेशस्त्रय्यात्मा स्रक्ष्रुवाद्युपलक्षणः तं तदा मनोजा देवं सर्वदेवमयं हरिम् यजन्ति विद्ययात्रय्या धर्मिष्ठा ब्रह्मवादिनः विष्णोर्यज्ञ पृष्णिगर्भः सर्वदेव उरुक्रमः वृषाकपेर्जयन्तश्च उरुगाय इतीर्यते द्वापरे भगवान् च्यामः पीतवासा निजायुधः श्रीवत्सादिभिरङ्कैश्च लक्षणैरुपलक्षितः तं तदा पुरुषं मर्त्या महाराजोपलक्षणम् यजन्ति वेदतन्त्राभ्यां परं जिज्ञासवो नृप नमस्ते वासुदेवाय नमः सङ्कर्षणाय च प्रद्युम्नायाणिरुद्धाय तुभ्यं भगवते नमः
नारायणाय ऋषये पुरुषाय महात्मने विश्वेश्वराय विश्वाय सर्वभूतात्मने नमः। इति द्वापर उर्वेश स्तुवन्ति जगदीश्वरं नानातंत्र विधानेन कलावपि यथा श्रुणो कृष्णवर्णं द्विषा कृष्णं सांगोपांगास्त्र पार्षदं यज्ञे संकीर्तन प्रायेर यजन्ति हि सुमेधसः येयं सदा परिभवग्नमभीष्टदोहं तीर्थास्पदं शिववीरिञ्चेनुतं शरण्यं मृत्यार्तिहं प्रणतपालभवाब्धिपोतं वन्दे महापुरुषते चरणारविन्दं त्यक्त्वा सुदुस्त्यजय सुरेप्सित राज्यलक्ष्मी धर्मिष्ट आर्यवचसा यदगादरण्यं माया मृगं दयितयेप्सित मन्वधावत् वन्दे महापुरुषते चरणारविन्दम् एवं युगानुरूपाभ्यां भगवान् युगवर्तिभिः मनोजैरेज्यते राजन् श्रेयसामीश्वरो हरिः कलिं सभा जयन्त्यार्या गुणज्ञासारभागिनः यत्र सङ्कीर्तनेनैव सर्वस्वार्थोऽभिलभ्यते न ह्यत परमो लाभो देहिनां भ्राम्यतामिह यतो विन्देत परमां शान्तिं नश्यति संश्रुतिः कृतादिशो प्रजा राजन् कलाविच्छन्ति सम्भवम् कलाकलो भविष्यन्ति नारायण परायणाः क्वचित् क्वचिन्महाराज द्रविडेषु च भूरिशः ताम्रपर्णी नदी यत्र कृतमाला पयस्विनी कावेरी च महापुण्या प्रतीचे च महानदी ये पिबन्ति जलं तासां मनोजा मनोजेश्वर प्रायो भक्ता भगवते वासुदेवे मलाशयाः देवर्षे भूताप्त नृणां पितॄणां न किं करोनाय मृणी च राजन् सर्वात्मनाय शरणं शरण्यं गतो मुकुन्दं परिहृत्य कर्तं स्वपादमूलं भजत प्रियस्य त्यक्तान्यभावस्य हरिपरेशः विकर्म यच्चोत्पतितं कथञ्चित् धुनाति सर्वं हृदि सन्निविष्टः नारद उवाच धर्मान् भागवतानित्थं श्रुत्वा तमिथिलेश्वरः जायन्ते यान् मुनीन् प्रीतः सोपाध्यायो ह्यप्यूजयत् ततोऽन्तर्धधीरे सिद्धाः सर्वलोकस्य पश्यतः
राजा धर्मानुपातिष्ठन् न वाप परमां गतिम् त्वमप्येतान् महाभाग धर्मान् भागवताश्रुतान् त्वमप्येतान् महाभाग धर्मान् भागवतान् श्रुतान् आस्तितश्रद्धया युक्तो निःसङ्गो यास्यसि परम् युवयो खलु दम्पत्योर्यशसा पूरितं जगत् पुत्रत्तावगमत्यद्वां भगवानीश्वरो हरिः दर्शनालिङ्गनालापैः शयनासनभोजनैः आत्मा वां पावितकृष्णे पुत्रस्नेहं प्रकुर्वतो वैरेण यं नृपतय शिशुपालपौण्ड्र शाल्वादयो गतिविलास विलोकनाद्यैः ध्यायन्त आकृतधिय शयनासनादो तत्साम्यमापुरणुरक्त धियां पुनः किम् मापत्य बुद्धे मकृताः कृष्णे सर्वात्मनीश्वरे माया मनुष्य भावेन गूढैश्वर्ये परे व्यये भो भारासुरराजन्यहन्त मे गुप्त ये सताम् अवतीर्णस्य निर्वृत्यै यशो लोके वितन्यते श्रीशुकोवच एतच्छ्रुत्वा महाभागो वसुदेवोऽति विस्मितः देवकी च महाभागा जहतुर्मोहमात्मनः इतिहासमिमं पुण्यं धारयेद्यः समाहितः सविधूयेह शमलं ब्रह्मभूयाय कल्पते इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे पञ्चमोऽध्यायः।